गावः सन्ति। ताभ्यः गोभ्यः सामान्यं जलं दद्मः चेदपि तत् सामान्यं जलं पीत्वा अमृततुल्यं प्राणाधारं क्षीरं यच्छन्ति। सर्पाः सन्ति। तेभ्यः सर्पेभ्यः अमृततुल्यं क्षीरं दद्मः चेदपि ते अत्यन्तं भयङ्करं प्राणहारकं विषं दास्यन्ति। अतः त्वं यद् ददासि तदेव आप्नोषि इति नास्ति नियमः। वयं किमपि वा दद्मः, परन्तु जनाः तेषां सविधे यदस्ति तदेव दातुं प्रभवन्ति। अवगतं खलु?